श्री गणेशाय नमः। ॐ अस्य श्री सिद्धकुञ्जिका स्तोत्रमन्त्रस्य सदाशिव ऋषिः, अनुष्टुप् छन्दः, श्री त्रिगुणात्मक देवताः, ॐ ऐं बीजम्, ॐ ह्रीं शक्ति, ॐ कीलकं, मम सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः। शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं, येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकम्, न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं, कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवानामपि दुर्लभं, गोपनीयं प्रयत्नेन स्वयोनिरेव पार्वती। मारणं मोहनम् अवश्यं स्तम्भनोच्चाटनादिकं, पाठमात्रेण संसिध्येत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चै, ॐ ग्लौं हुं क्लीं जुं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विच्चै, ज्वलं हं शं लं शं फट् स्वाहा। इति मन्त्र। श्रुं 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 शं फट् ऐं ह्रीं क्लीं ज्वल उज्ज्वल प्रज्वल ह्रीं ह्रीं क्लीं स्त्रावय स्त्रावय शापं नाशय नाशय, श्रीं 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 जुं सः स्त्रावय आदय स्वाहा। ॐ क्लीं हुं क्लीं ग्लौं जुं सः ज्वल उज्ज्वल मन्त्र प्रज्वल हं शं लं शं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै, नमस्ते मधुमर्दिनी, नमः कैटभारिण्यै, नमस्ते महिषादिनी, नमस्ते शुम्भहन्त्र्यै च निशुम्भासुरघातिनी, जाग्रतमी महादेवी जपं सिद्धं कुरुष्व मे। ॐ ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च ह्यैङ्कारी वरदायिनी विच्चे चाभ्यदा नित्यं नमस्ते मन्त्ररूपिणी। धां धिं धुं दुर्जटे पत्नी वां वैं वाग्धीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु। हुं हुं हुंकार रूपिण्यै झं झं जम्भनादिनी झ्रां झ्रीं झ्रूं भालनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। ॐ अं कं चं टं तं पं यं शं विं दुं ऐं विं हं क्षं दिजाङ्ग्रं दिजाङ्ग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। ॐ अं कं चं टं तं पं सां विदुरां विदुरां विमर्दय विमर्दय। ॐ ह्रीं क्षां क्षीं स्त्रीं जीवय जीवय त्रोटय त्रोटय जम्भय जम्भय दीपय दीपय मोचय मोचय हुं फट् ज्रां वौषट्। ऐं ह्रीं क्लीं रञ्जय रञ्जय सञ्जय सञ्जय गुञ्जय गुञ्जय बन्धय बन्धय भ्रां भ्रीं भ्रूं भैरवी भद्रे संकुच संकुच त्रोटय त्रोटय म्लीं स्वाहा। ॐ पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा म्लां म्लीं लुं मूल विस्तरणा कुञ्जिका स्तोत्र हेतवे शां शीं शुं सप्तसती देव्या मंत्रसिद्धिं कुरुष्व मे। कुञ्जिकायै नमो नमः। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागृति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिका देवी हीना सप्तसती पठेत् न तस्य जायते सिदरणीय रुदनं यथा। इति श्रीरुद्रयामले गौरीतन्त्रे शिवपार्वती संवादे सिद्धकुञ्जिका स्तोत्रं सम्पूर्णम्।